शिक्षकस्य भाषणशैली प्रश्नकरणशैली च कीदृशी स्यात्। कक्षायां यदा शिक्षकः गच्छति तस्मिन् समये शिक्षकः यदा भाषणं ददाति इत्युक्ते कमपि विषयं बोधयति अथवा प्रश्नं पृच्छति अथवा किमपि कार्यं करोति तस्मिन् समये तस्य भाषणशैली तस्य कथनशैली कीदृशी भवेत् एव। यान्त्रिकी यथा यन्त्रं गच्छति फटाफट शीघ्रातिशीघ्रं तद्वत् एव, अथवा विचित्र किन्तु भिन्नरूपेण, तथैव अथ वैविध्यपूर्ण भिन्नभिन्नरूपेण, अथवा वैयक्तिक समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किं सम्भवितुम् अर्हति भवन्तः अत्र निश्चयेन वदन्तु। शिक्षकस्य भाषणशैली अथवा प्रश्नकरणशैली कक्षासु कथं भवेत्, कीदृशी भवेत्। मित्राणि पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति शिक्षकस्य भाषणशैली अथवा प्रश्नकरणशैली व्यक्तिगती भवेत्, वैयक्तिकी भवेत् एव, व्यक्तिगतदृष्ट्या एव सम्यक् भवेत्। यदा कदापि वयं कक्षासु भवामः तत्र अस्माकं सर्वदा ध्यानं भवेत्, अस्माकं भाषणशैली सर्वदा व्यक्तिगतरूपेण भवेत्, छात्राणाम् अनुकूलं भवेत् एव, न तु यन्त्रवत् एव शीघ्रातिशीघ्रं वक्तव्यं, तथा न विचित्रापि न भवेत्, वैविध्यपूर्ण भिन्नभिन्नशैल्या अपि न भवेत्, सर्वदा व्यक्तिगतरूपेण भवेत्, येन अपि छात्राः वैयक्तिकरूपेण भवति चेत् छात्राः अत्यधिक उत्साहिताः भवन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। शिक्षणे भिन्नभिन्नविधीनां प्रयोगं किमर्थं क्रियते। शिक्षाक्षेत्रे किमर्थं वयं भिन्नभिन्नविधीनां प्रयोगं कुर्मः एव। एतैः शिक्षणं प्रभावपूर्णं भवति, शिक्षणं दीर्घं भवति, शिक्षणं शीघ्रं भवति, एतैः शिक्षकस्य कालयापनं भवति। विधिविषये एकवारम् अवगच्छन्तु। यथा भवन्तः पश्यन्तु, गद्यशिक्षादानार्थं या विधि प्रचलति सा विधिः एव पद्यपाठनार्थं न चलति। गद्यपाठनार्थं व्याकरण अनुवाद विधि चलति, किन्तु पद्यपाठनार्थं किं भवति, अन्वय विधि चलति। अन्वय पद्धति द्वारा वयं पाठयामः, तत्रापि खण्डान्वय पद्धति अस्ति, दण्डान्वय पद्धति अस्ति। तथा व्याकरण पाठनार्थं भवन्ति इति पश्यन्ति चेत् आरोह पद्धति अथवा अवरोह पद्धति एव प्रचलति। अतः एतः पद्धति अपि तत्र प्रचलति एव, पद्धतयः अपि प्रचलति एव। अतः भिन्नभिन्नविधीनां प्रयोगस्य कः अभिप्रायः अस्ति इति प्रश्नं करोति एव। भिन्नभिन्नविधीनां प्रयोगस्य कः अभिप्रायः अस्ति पश्यामः चेत् एते शिक्षणं प्रभावपूर्णं भवति। यदि भिन्नभिन्नविधीनां वयं प्रयोगं कुर्मः, यथा व्याकरण अनुवादपद्धतिं गद्यशिक्षादानक्षेत्रे, अन्वयपद्धतिं पद्यशिक्षादानक्षेत्रे, व्याकरणशिक्षादानक्षेत्रे आरोह अथवा अवरोह पद्धतिं पालयामः, तर्हि शिक्षणम् अस्माकं किं भवति, प्रभावपूर्णं भवति। अनेन छात्राः शीघ्रम् अस्माकं विषयम् अवगन्तुं शक्नुवन्ति। तथैव शिक्षणं दीर्घं विधीनां प्रयोगं कुर्मः चेत् शिक्षणं लघु भवति एव, अधिककाल तत्र न गच्छति एव। शिक्षणं शीघ्रं समाप्तम् अपि न भवति, समयेन समाप्तं भवति, पूर्वयोजनयुक्तं भवति। विधीनां प्रयोगं कुर्मः चेत् तत्र योजना आगच्छति, एते शिक्षकस्य कालयापनं भवति। एतदपि नास्ति यद् शिक्षकस्य अत्र केवलं शिक्षकः आगच्छति कालसमयस्य अतिवाहितं करोति, तदपि नास्ति। अतः सम्यक् विकल्पः अत्र भवति, एतैः शिक्षकः शिक्षणं प्रभावपूर्णं भवति एव। समीचीनं विकल्पः भवति, एतैः शिक्षणं प्रभावपूर्णं भवति। परवर्ती प्रश्नं भवति, शिक्षणार्थं योजना कदा निर्मेया। शिक्षणार्थम् इत्युक्ते पाठनार्थं, शिक्षणम् इत्युक्ते अत्र अवबोधनं भवेत् एव पाठनार्थम् अथवा शिक्षणार्थं योजना कदा निर्मेया, योजनायाः निर्माणं कदा भवेत्। यदि भवन्तः छात्रान् यदि कक्षासु पाठनार्थं गच्छन्ति, योजनां कदा कुर्वन्ति, पाठनात् परं, यदा कदापि, पाठनात् पूर्वं, पाठनकाले। छात्रान् यदि पाठयितुं गच्छन्ति तदर्थं प्रारम्भिकसमये किं करणीयम् अस्ति, पाठयोजनायाः निर्माणं करणीयम् अस्ति। पाठनात् पूर्वं पाठयोजनायाः निर्माणं करणीया एव। तत्र पाठयोजनायां किम् आगच्छति, प्रस्तावना आगच्छति, उद्देश्यकथनम् आगच्छति, पुनश्च विधीनाम् अपि चर्चा भवति, अन्ते गृहकार्यम् आगच्छति, मूल्याङ्कनं भवति। अतः अत्र प्रश्नं करोति, शिक्षणार्थं योजना कदा निर्मेया। अत्र पश्यामः चेत् शिक्षणार्थं योजनायाः निर्माणं कदा करणीयम् इत्युक्ते पाठनात् पूर्वं, यदा भवन्तः पाठयितुं गच्छन्ति कक्षां प्रति, ततः पूर्वमेव भवन्तः पाठयोजनायाः निर्माणं कर्तुम् अर्हन्ति एव। इत्युक्ते यथा भवन्तः कुत्रचित् भ्रमणाय गच्छन्ति, तदर्थं पूर्वमेव ब्लू प्रिण्ट् निर्माणं कुर्वन्ति, तदेव उच्यते पाठयोजना शिक्षादानक्षेत्रे। यथा भ्रमणाय गमनात् पूर्वं यथा भवन्तः ब्लू प्रिण्ट् निर्माणं कुर्वन्ति खलु, कुत्र गन्तव्यं, यदि काश्मीरं प्रति गच्छन्ति, अहं केन मार्गेण गमिष्यामि, कुत्र अवतरणं करिष्यामि इत्यादि विषये यथा चिन्तयन्ति, तथैव अपि शिक्षादानक्षेत्रे अपि करणीयमेव। तदेव शिक्षादानक्षेत्रे पाठ्ययोजना इति उच्यते। परवर्ती प्रश्नं प्रति गच्छामः। प्रश्नः भवति, यदा कक्षायां कोऽपि छात्रः उत्तरं वक्तुं समर्थः न भवति तदा अध्यापकः किं कुर्यात्। यथा प्रश्नः अस्ति एव, कक्षायां किमस्ति, कोऽपि छात्रः उत्तरं वक्तुं समर्थः नास्ति, उत्तरं वक्तुं न अर्हति, तस्मिन् क्षेत्रे भवन्तः अध्यापकत्वेन किं कर्तुम् अर्हन्ति इति प्रश्नं करोति एव।
स्वयम् उत्तरेत् तस्मिन् क्षेत्रे भवान् स्वयमेव तस्य उत्तरं वदिष्यति एतस्य उत्तरम् एतद् भवति इति। यथा भवान् पृष्टवान् बालकशब्दस्य षष्ठी बहुवचनं किम् अस्ति, तस्मिन् स्थाने छात्रः उत्तरं न उक्तवान्, अतः भवान् तत्र स्वयं वदिष्यति वा बालकशब्दस्य षष्ठी बहुवचनं भवति बालकानाम्, एतत् करिष्यति वा। शारीरिकं दण्डं दद्यात्, यदि सः उत्तरं न वक्तुं पारयति तस्य शारीरिकदण्डं, शारीरिकदण्ड मानसिकदण्ड मध्ये प्रभेदः भवति। मानसिकदण्ड भवति भर्त्सना इति, किन्तु शारीरिकदण्ड किं भवति, ताडनम् इति। अतः यदि सः उत्तरं वक्तुं समर्थः न भवति तं ताडयिष्यति वा, अथवा अन्यान् छात्रम् उत्तरं वक्तुम् आदेशत् बालकः यदि छात्रः बालकशब्दस्य षष्ठी बहुवचनं न उक्तवान्, अनन्तरं भवान् किं करिष्यति, अन्यम् अनुक्षणमेव अपरमेकं छात्रं पृच्छति वा, अथवा छात्राणाम् अनुत्तरस्य कारणं ज्ञातुं यतेत्। यतेत् इत्युक्ते तस्य उत्तर अनुत्तरस्य कारणं ज्ञातुं भवान् इच्छति एव। यदा कोऽपि छात्रः कक्षायां किं करोति, उत्तरं वक्तुम् असमर्थः भवति, तदा अस्माकं कृते किं करणीयं, तस्य अनुत्तरस्य कारणं ज्ञातुं चेष्टां करणीयमेव। सः किमर्थम् उत्तरं दातुम् असमर्थः भवति, तस्य कथने कापि समस्या अस्ति वा, तस्य भाषणे कापि समस्या अस्ति वा, अथवा सः शब्दानां रटनं न इच्छति इत्यादि विषये ज्ञातुम्, अथवा तस्य संस्कृते रुचिः अस्ति अथवा नास्ति इत्यादि विषये तस्य अनुत्तरस्य कारणं ज्ञातुं सर्वदा अस्माकं प्रयासः भवेत् एव। परवर्ती प्रश्नं प्रति गच्छामः एव। पञ्चमः प्रश्नः अस्ति, कक्षा प्रबन्धनस्य मुख्य उत्तरदायित्वं कस्य। प्रबन्धनम् इत्युक्ते व्यवस्थितरूपेण छात्राणाम् उपवेशनम् अथवा कक्षां समुचितरूपेण चालनं। कक्षा प्रबन्धनस्य मुख्य उत्तरदायित्वं कस्य भवति। एक कक्षा अस्ति, तस्य सम्यक् रूपेण परिचालनं, तस्य उत्तरदायित्वं कस्य भवति। कक्षा नायकस्य इत्युक्ते क्लास् मोनिटर्, अथवा कक्षा शिक्षकस्य यः क्लास् टीचर् भवति तस्य वा, अथवा संस्कृत अध्यापकस्य, अथवा संस्कृत अध्यापकः यः अस्ति तस्य मुख्य दायित्वं भवति, अथवा गणित अध्यापकस्य। समीचीनम् उत्तरं किं भवति, भवन्तः वक्तुम् अर्हन्ति एव। कक्षा प्रबन्धनस्य मुख्य दायित्वं कस्य भवति इत्युक्ते कक्षा सम्यक् रूपेण कथं प्रचलिष्यति तस्य मुख्यम् उत्तरदायित्वं कस्य भवति इति प्रश्नं करोति अत्रैव। यदि पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति कक्षा शिक्षकस्य। यः कक्षा शिक्षकः अस्ति तस्यैव मुख्य दायित्वं भवति एव, यः क्लास् टीचर् भवति तस्यैव मुख्य दायित्वं भवति। यथा कक्षासु किं भवति, केचन सम्यक् द्रष्टारः न भवन्ति, केचन छात्राः तादृशाः भवन्ति ये सम्यक् रूपेण द्रष्टुं न पारयन्ति, अतः तादृशान् छात्रान् अग्रे उपवेशनं भवेत्। येषां किम् आयुः न वक्तव्यमेव, उच्चता न्यूना अस्ति, तान् छात्रान् इत्युक्ते ये वामनाः छात्राः सन्ति, वामनाः छात्राणाम् अपि अग्रे उपवेशनं कारणीयं। दुष्टछात्राणां कथम् उपवेशनं भवेत्, बालिकानाम् उपवेशनं कथं भवेत्, एतेषु सर्वेषु विषयेषु अधिकाधिक ध्यानं कः ददाति, कक्षा शिक्षकः। कक्षा शिक्षकः यदि सम्यक् भवति चेत् सा कक्षा सम्यक् सर्वदा भवति एव। अस्तु, अग्रे पश्यामः परवर्ती प्रश्नं। कक्षा शिक्षकस्य मुख्यदायित्वं कस्य भवति, कक्षा प्रबन्धनस्य मुख्यदायित्वं कस्य भवति, कक्षा शिक्षकस्य एव। परवर्ती प्रश्नः अस्ति, शिक्षकेण शिक्षणस्य कः पक्षः अवलम्बनीयः। शिक्षकेण इत्युक्ते शिक्षकद्वारा शिक्षणस्य इत्युक्ते पाठनस्य कः पक्षः अवलम्बनीयः, कलात्मकपक्षः, वैज्ञानिकात्मकपक्षः, उभौ अपि न किमपि। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। शिक्षकेण शिक्षकस्य शिक्षणस्य कः पक्षः अवलम्बनीयः। एकः शिक्षकः अस्ति, सः शिक्षणस्य कं पक्षमेव अवलम्बनं करणीयः अस्ति। विकल्पद्वयम् अत्र पश्यन्तु, कलात्मकपक्षः अथवा वैज्ञानिकात्मकपक्षः। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति उभौ अपि। एकः शिक्षकः सर्वदा कलात्मकपक्षमपि आचरति, इत्युक्ते यथा कला इत्युक्ते सङ्गीतम् अपि कदाचित् कक्षायाम् अपि गीतं गातुम् अर्हति, गीतद्वारा अपि छात्रान् पाठयितुम् अर्हति, नृत्यद्वारा अपि छात्राणां मनोरञ्जनद्वारा अपि पाठयितुम् अर्हति। अतः कलात्मक भवितुम् अर्हति वैज्ञानिकात्मकपक्ष इत्युक्ते कदाचित् समुचित उद्बोधनद्वारा अपि छात्रान् बोधयितुम् अर्हति। अतः सम्यक् विकल्पः भवति उभौ अपि। परवर्ती प्रश्नं प्रति गच्छामः। शिक्षकस्य सर्वाधिकं महत्त्वपूर्णं कार्यम् अस्ति। यः शिक्षकः अस्ति तस्य सर्वाधिकं महत्त्वपूर्णं कार्यं किं भवति। छात्राणां मूल्याङ्कनम्, अध्ययनयोग्यपरिस्थितीनां निर्माणम्, अथवा छात्राणां दोषज्ञापनम्, अथवा अतिरिक्तकालांशे अपि पाठनम्। एकः शिक्षकस्य सर्वाधिकं महत्त्वपूर्णं कार्यं किं भवति। यः कोऽपि शिक्षकः भवति तस्य उत्तमं कार्यं किम् अस्ति, छात्राणां मूल्याङ्कनं। कदाचित् अयं विकल्पः अपि सम्यक् भवितुम् अर्हति। छात्राः कथं पठन्ति, कथं न पठन्ति इत्यादीनां मूल्याङ्कनमपि शिक्षकः कर्तुम् अर्हति। अन्यथा मूल्याङ्कनं न भवति चेत् छात्राणां ज्ञानस्य मापनं कर्तुं न शक्नुमः। अतः कदाचित् मूल्याङ्कनम् इति विकल्पः भवितुम् अर्हति। द्वितीयविकल्पः अस्ति अध्ययनयोग्यपरिस्थितिनिर्माणम्। अयं विकल्पः
सम्पूर्णरूपेण शुद्धं भवति। यतोहि पश्यन्तु, छात्राः विभिन्नसमये भिन्नभिन्नपरिस्थितिषु भवन्ति। कदाचित् भवन्तः यदि अन्तिमकक्षां प्रति गच्छन्ति, तस्मिन् समये छात्राः पठितुं न इच्छन्ति। अतः तस्मिन् परिस्थितिसमये भवान् कथं पाठयिष्यति, तस्मिन् समये परिस्थिति अनुगुणं कथं व्यवस्था करिष्यति, एतादृशं चिन्तनं तत्र आवश्यकं भवति एव। अतः अयं विकल्पः अत्यन्तं शुद्धं भवति पूर्वविकल्पापेक्षया। तृतीयविकल्पः पश्यन्तु, छात्राणां दोषज्ञानं। छात्राः कुत्र कुत्र दोषं कुर्वन्ति तद् केवलं ज्ञातव्यं वा, एतत् तु अशुद्धं भवति एव। अन्तिमविकल्पः अस्ति अतिरिक्तकालांशे पाठनम्। एतत् कदापि न करणीयमेव। पश्यन्तु, अहमपि गच्छामि अतिरिक्तकालांशे, यदि प्राप्नोमि चेत् तस्मिन् समये अपि अहं कक्षां प्रति गच्छामि, किन्तु तत्र छात्रान् पाठयामि। तस्मिन् समये अहं किं करोमि, छात्राणां केवलं संस्कृतमाध्यमेन संस्कृतस्य मनोरञ्जनं करोमि। यथा शरीराङ्गानां नामानि तान् पाठयामि, तद् विषयबहिर्भूतं भवति। क्रीडाद्वारा पाठयामि, संस्कृतक्रीडां कारयामि। अनेन किं भवति, छात्राणां संस्कृते रुचिः आगच्छति, संस्कृते तेषां रुचिः वर्धते एव। अतः अयं विकल्पः अपि न भवति। अतिरिक्तकालांशे पाठनं न समीचीनं भवति। अतः सम्यक् विकल्पः अत्र भवति अध्ययनयोग्यपरिस्थितीनां निर्माणं। ते यथा पठिष्यन्ति तदर्थम् अस्माकं सर्वदा प्रयासः करणीयः एव। अतः सम्यक् विकल्पः अत्र द्वितीयविकल्पे भवति अध्ययनार्थं योग्यपरिस्थितेः निर्माणमेव। अष्टमप्रश्नः अस्ति, अध्यापकस्य कार्यदक्षता वर्धते। एकस्य अध्यापकस्य कार्यदक्षता कदा वर्धते, कदा वर्धनं भवति एव? पदोन्नतिप्रदानेन, कठोरप्रशासनेन, कृतकार्यस्य प्रोत्साहनेन अथवा उत्तमवेतनेन। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अध्यापकस्य कार्यक्षमता कदा वर्धते? पश्यामः चेत् अत्र समीचीनं विकल्पः भवति एव, कृतकार्यस्य प्रोत्साहनेन। प्रोत्साहने इत्युक्ते अत्र भवन्तः वक्तुम् अर्हन्ति एव अभिप्रेरणा इति। अभिप्रेरणा एव तस्य अन्य एक इत्युक्ते मनोवैज्ञानिकभाषा भवति एव अभिप्रेरणा इति। अध्यापकस्य कार्यदक्षता कदा वर्तते? यथा भवन्तः द्रष्टुम् अर्हन्ति, कक्षासु केचन बालाः भवन्ति, अथवा अस्माकं मित्रेषु अपि केचन एतादृशानि मित्राणि भवन्ति, ये खलु कदाचित् किमपि कर्तुम् अर्हन्ति। किमर्थं नाम तेषां किञ्चित् उत्साहवर्धनम् अन्ये छात्राः कुर्वन्ति। अतः किं भवति, तेषां सर्वे किं कुर्वन्ति, अधिकं कार्यं कर्तुम् इच्छन्ति। तथैव एकः अध्यापकः कदा कार्यं करिष्यति, तस्य पदोन्नति भवति चेत् कदापि सः कार्यं कर्तुं न इच्छति। पदोन्नति भवति चेत् सः आनन्देन सानन्दम् एव निवसति। अतः अयं विकल्पः शुद्धं भवति। कठोरप्रशासनं भवति चेत् तस्मिन् क्षेत्रे किं भवति, सः कार्यात् मुक्तः भवितुम् इच्छति, न तु अधिकं कार्यं कर्तुम् इच्छति। अतः अयं विकल्पः अपि न भवति। पुनश्च उत्तमवेतनेन, उत्तमवेतनम् अपि प्राप्नोति चेत् अपि सः सुखेन नाम निवासं कर्तुम् इच्छति। अतः अयं विकल्पः अपि न भवति। अतः पश्यामः चेत् समीचीनः विकल्पः भवति कृतकार्यस्य प्रोत्साहनेन। यत् किमपि करोति तस्य प्रोत्साहनद्वारा एव सः अग्रे कर्तुम् इच्छति। अतः समुचितः विकल्पः भवति एव, कृतकार्यस्य प्रोत्साहनेन एव सः अग्रे तस्य वर्धनं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। कक्षायां शिक्षणं प्रभावितं न भवति। कक्षायां शिक्षणं कदा प्रभावितं न भवति? वातावरणेन, अध्यापनेन, छात्रेण, क्रीडाङ्गणस्य आकारेण। कक्षायां शिक्षणं कदा प्रभावितं न भवति? अत्र पश्यामः चेत् कक्षायां शिक्षणं कदा प्रभावितं न भवति। यदि कक्षायाः रूपं क्रीडाङ्गणवत् अस्ति चेत् तत्र कक्षा किं भवति, समीचीनं न भवति। अत्र सम्यक् विकल्पः अत्र चतुर्थविकल्पः भवति एव। परवर्ती प्रश्नः अस्ति, शिक्षणं नाम किं? शिक्षणम् इत्युक्ते किम् अस्ति? भाषणं, लेखनं, वाचनम् अथवा बोधनं? समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। शिक्षणम् इत्युक्ते किं भवति? शिक्षणं नाम किम्? एतस्य उत्तरं भवन्तः वक्तुम् अर्हन्ति। शिक्षणं नाम किं? भाषणम् अथवा लेखनं, वाचनम् अथवा बोधनं? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति बोधनम् इति। शिक्षादानम् इत्युक्ते बोधनं भवति। भाषणं नास्ति, नेतारः अपि भाषणं प्रदानं कुर्वन्ति, किन्तु तद् शिक्षणम् इति न उच्यते। लेखनम् अपि शिक्षणम् इति न उच्यते। लिखामः चेत् केवलं वयं लिखामः चेत् छात्राः ज्ञानं प्राप्स्यन्ति, एतदपि सम्यक् न भवति। वाचनं केवलं भाषणं भवति, अनेनापि लाभः नास्ति। अतः सम्यक् विकल्पः अत्र भवति शिक्षणं नाम बोधनम् इति। छात्राणां बोधनम् एव शिक्षणम् इति उच्यते एव। परवर्ती प्रश्नं प्रति गच्छामः। वैदिककाले शिक्षा कीदृशी आसीत्? अत्यन्तं महत्त्वपूर्णः प्रश्नः भवति एव। पुनश्च एते प्रश्नाः अपि विगतेषु वर्षेषु अपि शिक्षाशास्त्री परीक्षासु अपि आसन् एव। अहं तथा यथावत् एव न स्थापयामि भवतां पुरस्तात्। एते प्रश्नाः पूर्वमपि परीक्षासु आसन् एव। वैदिककाले शिक्षा कीदृशी आसीत्? लैखिकी, साङ्केतिकी, मौखिकी, प्रायोगिकी? यदि वयं पश्यामः चेत् भाषा भवति अस्माकं द्विविधा।
एकं भवति लिखितभाषा, अन्यम् एकम् आसीत् मौखिकभाषा। तथैव शिक्षादानमपि आसीत् पूर्वस्मिन् काले। मौखिकी आसीत्, अनन्तरम् आसीत् इदानीं यत् चलति तद् भवति लेखिकी। किन्तु वैदिककाले शिक्षाव्यवस्था कीदृशी आसीत्? वैदिककाले यदि पश्यामः चेत् वैदिककाले शिक्षाव्यवस्था प्रायोगिकी आसीत् एव। यथा गुरुकुलेषु शिक्षाव्यवस्था आसीत्, तत्र छात्राः पठनाय गच्छन्ति स्म, तत्रापि कृषिकार्यविषये ज्ञातवन्तः, गोपालनविषये अपि ते ज्ञातवन्तः, पुनश्च लौहकार्यविषये अपि तेषां ज्ञानं वर्धनम् अभवत् एव, धनुर्विद्या अपि ते ज्ञातवन्तः, युद्धविद्या अपि ते ज्ञातवन्तः, पुनश्च औषधीयगुणानाम् औषधीयवृक्षाणां विषये अपि ज्ञातवन्तः। अनेन वक्तुं पारयामः यत् तस्मिन् समये यत् शिक्षा आसीत् सा शिक्षा आसीत् प्रायोगिकी शिक्षा एव। इदानीं केवलं तु अस्माकं ज्ञानवर्धनं भवति, न तु वयम् उद्योगं प्राप्तुं शक्नुमः। अतः मध्ये मध्ये वारं वारं प्रवेशिकापरीक्षा भवति, किन्तु तस्मिन् समये शिक्षा एव तादृशी आसीत् यत् पठनात् परं छात्रः स्वयमेव भिन्नभिन्नक्षेत्रेषु अपि कार्य सम्यक् विकल्पे प्रायोगिकी इति। परवर्ती प्रश्नः अस्ति एव, बौद्धशिक्षायाः प्रमुखं केन्द्रं किम्? तक्षशिला, पाटलिपुत्रं, विक्रमशिला, नालन्दा। अत्यन्त सरलः एव प्रश्नः अस्ति एव। बौद्धानां कृते शिक्षणस्य उपयुक्तस्थानं किम् आसीत् एव? पश्यामः चेत् अत्र समीचीनं विकल्पः भवति एव नालन्दा इति। नालन्दा विश्वविद्यालयः एव बौद्धानां कृते उपयुक्तशिक्षणस्थानम् एव आसीत् एव। यत् इदानीं खलु बिहारप्रदेशः अस्ति, बिहारप्रदेशस्य प्रमुखं शिक्षणस्थानमेव आसीत् नालन्दा विश्वविद्यालयः। पुनश्च मोगलानाम् एव आगमनात् परमेव तस्य विश्वविद्यालयस्य ते नष्टं कृतवन्तः। बहूनां पुस्तकानाम् अपि ते अग्निसंयोगं कृत्वा अपि नष्टं कृतवन्तः एव। पाटलिपुत्रं तस्यैव प्रदेशस्य राजधानी आसीत् एव तस्मिन् समये, यत् खलु इदानीं पाट्ना इति उच्यते, तस्मिन् समये तस्य नाम आसीत् एव पाटलिपुत्रम् इति। परित्यजन्तु एव। बौद्धानां प्रमुखं शिक्षणकेन्द्रं किम् आसीत् इत्युक्ते तस्य समीचीनम् उत्तरं भवत्येव नालन्दा विश्वविद्यालयः इति। परवर्ती प्रश्नः अस्ति, एतेषु कः संस्कारः शिक्षाप्रवेशस्य अर्थं बोधयति? एतेषु कः संस्कारः शिक्षाग्रहणस्य प्रथमं सोपानं भवति? गर्भधानं, चूडाकर्मः, उपनयनं, पाणिग्रहणं। पाणिग्रहणम् इत्युक्ते भवति विवाहसंस्कारः इति। सामान्यरूपेण सर्वेषां संस्काराणां विषये बोधयामि एव। गर्भधानं, यदा गर्भे धारणं भवति शिशुः तस्मिन् समये एव भवति। इदानीम् एषः संस्कारः न प्रचलति प्रायः। पुनश्च द्वितीयमस्ति उपनयनम्। उपनयनेनैव तस्य शिक्षाग्रहणस्य प्रारम्भः भवति, अतः अयं विकल्पः अत्र शुद्धं भवति। पाणिग्रहणम् इत्युक्ते विवाहं भवति, अयं विकल्पः अपि न भवति। चूडाकर्म अपि नास्ति, गर्भधानम् अपि नास्ति। सम्यक् विकल्पः अस्ति एव अत्र उपनयनं संस्कारः इति। षोडशसंस्काराणां विषये भिन्नरूपेण स्वतन्त्रं वीडियोम् अपि निर्मामि एव, तदपि भवन्तः तत्रापि द्रष्टुम् अर्हन्ति एव। परवर्ती प्रश्नमस्ति एव, यदि भवतः कक्षायाम् एकः छात्रः गृहकार्यं न करोति तदा भवान् किं करोति? पुनश्च मनोवैज्ञानिकसन्दर्भात् प्रश्नः अस्ति, यदि भवतः कक्षातः यदि कश्चन छात्रः गृहकार्यं न करोति तस्मिन् समये भवान् किं करोति एव? कक्षातः बहिर्गच्छतु इति आदिक्ष्यते, आदेशं ददाति। भवान् गृहकार्यं न करोति इतः कक्षातः बहिर्गच्छतु इति आदेशं ददाति। प्रधानाचार्यं सूचयिष्यति, साक्षात् एव यः प्रधानाचार्यः अस्ति तस्मै सूचयिष्यति एषः गृहकार्यं न करोति इति। तस्य कारणं ज्ञास्यति, सः किमर्थं न कृतवान् गृहकार्यं, तस्य कारणं ज्ञातुम् इच्छति। कारणं ज्ञात्वा निवारणाय सहायतां करिष्यति, अथवा कारणं ज्ञातवान् इदानीं तस्य सहायतां करिष्यति। सः गृहकार्यं किमर्थं न कृतवान्? सः दिनद्वयम् अनुपस्थितः आसीत्, अतः सः विषयं न अवगतवान्, अतः सः गृहकार्यं न कृतवान्। अतः तस्य कारणं ज्ञातवान्, कारणं ज्ञात्वा तस्य निवारणं करोति। अतः इदानीम् अन्य कश्चन उत्तमछात्रः अस्ति, तं छात्रमेव वदति एव, कुशाग्रछात्रः अस्ति, तं छात्रं वदति भवान् भवतः उत्तरपुस्तिकां ददातु। उत्तरपुस्तिकाम् आनीय यः गृहकार्यं न कृतवान् तस्मै ददाति। अनेन तस्य समाधानम् अभवत् एव। अतः भवान् एक उत्तम शिक्षकरूपेण किं करिष्यति? अत्र पश्यामः चेत् समीचीनं विकल्पः भवति एव, चतुर्थविकल्पः एव। तस्य कारणं प्रारम्भिकसमये ज्ञातव्यं, कारणं ज्ञात्वा एव तस्य समाधानं करणीयम् एव। परवर्ती प्रश्नं प्रति गच्छामः। 15 अस्ति। परवर्ती प्रश्नः भवति एव, शिक्षकः छात्रेभ्यः गृहकार्यं ददाति यतोहि शिक्षणे तद् अनिवार्यसोपानम् अस्ति। छात्राणां स्वाध्याये रुचिः वर्धते, छात्राणां गृहकार्यं कर्तुं वाञ्छन्ति, संरक्षकाः सन्तुष्टाः भवन्ति। समीचीनम् उत्तरं किं भवति भवन्तः वक्तुम् अर्हन्ति एव। गृहकार्यप्रदानस्य किं मुख्यलक्ष्यम् अस्ति? पश्यामः चेत् अत्र गृहकार्यस्य मुख्यलक्ष्यं भवति छात्राणां स्वाध्याये रुचिः वर्धते। वयं गृहकार्यं दद्मः, गृहकार्यप्रदानेन ते गृहं गत्वा तत् स्वयं लिखन्ति अथवा स्वयं पठन्ति, अनेन तेषां किं भवति? स्वाध्याये एव रुचिः वर्धते एव। परवर्ती प्रश्नं प्रति गच्छामः।
गृहकार्यदानस्य उद्देश्यम् अस्ति, गृहकार्यप्रदानस्य किम् उद्देश्यम् अस्ति एव, अधीतस्य दृढीकरणं, भाषणकौशलस्य विकासः, वाचनकौशलस्य विकासः, श्रवणकौशलस्य विकासः। समीचीनम् उत्तरं किं भवति, भवन्तः वक्तुम् अर्हन्ति एव। गृहकार्यप्रदानस्य मुख्यम् उद्देश्यं किम् अस्ति, अत्र पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति। वयं किमर्थं गृहकार्यं दद्मः, यत् वयं कक्षायां पाठितवन्तः तस्य एव मुखस्थं भवतु छात्राणाम्, एतदेव अस्माकं किं भवति, मुख्यम् उद्देश्यं भवति। गृहकार्यप्रदानस्य मुख्यम् उद्देश्यं किं भवति, अधीतस्य विषयस्य दृढीकरणम् एव तेषां मुख्यं लक्ष्यं भवति एव। यत्किमपि वयं कक्षासु पाठितवन्तः तत् छात्राणां मुखेषु भवतु इति अस्माकं मुख्यं लक्ष्यं भवति एव। परवर्ती प्रश्नमस्ति, शिक्षा एतदर्थम् अपेक्षते। प्रश्नं पुनः एकवारं पठामि। शिक्षा एतदर्थम् अपेक्षते, जनाः विद्वांसं कर्तुं, जनस्वावलम्बीन् कर्तुं, जनं धनोपार्जनयोग्यं कर्तुं, जनविवाहार्थं सिद्धं कर्तुं। अन्तिमविकल्पः तु कदापि न भवति, यतोहि वयं पश्यामः साम्प्रतिककाले बहवः तादृशाः विद्वांसः सन्ति, सामान्यरूपेण संस्कृतक्षेत्रे अपि ये खलु विद्यावारिधि PhD अपि समाप्तं कृतवन्तः, ज्ञानम् अर्जितवन्तः, किन्तु तादृशाः अपि सन्ति, किन्तु तेषां विवाहः न भवति। किमर्थम्, उद्योगः नास्ति इति। अतः विवाहार्थं तु न भवति शिक्षा। अतः सम्यक् विकल्पः किं भवति, भवन्तः वक्तुम् अर्हन्ति एव। विद्वान् अस्ति, अतः अपि तदर्थमपि शिक्षा न भवति। अतः सम्यक् विकल्पः पश्यामः चेत् स्वावलम्बीन् कर्तुमेव, सः जनः स्वावलम्बी भवतु, एतदर्थमेव शिक्षा अस्माकं प्रदानं भवति एव। धनोपार्जनयोग्य कर्तुमपि आवश्यकं न भवति एव। सम्यक् विकल्पः भवति, जनस्वावलम्बिनं कर्तुमेव शिक्षा आवश्यकी भवति एव। शिक्षा किमर्थम् आवश्यकम् इत्युक्ते जनं स्वावलम्बिनं कर्तुमेव शिक्षा आवश्यकी भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। 18 प्रश्नः अस्ति, ग्रामीणक्षेत्रे शिक्षायाः विकासस्य प्रधानं लक्ष्यं किम्। ग्रामीणक्षेत्रे वयं पश्यामः, ग्रामीणक्षेत्रे छात्राः तथा अधिकं न पठन्ति, तदर्थं सर्वकारः बहु किमपि करोति। अतः ग्रामीणक्षेत्रे शिक्षायाः विकासाय प्रधानं लक्ष्यं किम् अस्ति। प्राथमिकप्रौढशिक्षायोः प्रचारः, पुनश्च नगरसुखं बोधनं। ते नाम ग्रामीणक्षेत्रे भवन्ति, अतः नगरस्य सुखं न जानन्ति, अतः नगरस्य सुखविषये ते ज्ञास्यन्ति, तदर्थं शिक्षाप्रदानं भवति वा। उच्चशिक्षणस्य ज्ञानप्रदानम्, उच्चशिक्षणम् अपि ते प्राप्स्यन्ति, तदर्थं ज्ञानप्रदानम्। अथवा यतोहि ग्रामीणस्तरे अथवा ग्रामात् बहिः गमनं दर्शनं। यदि पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव। प्राथमिकप्रौढशिक्षायोः प्रचारः एव अत्र ग्रामीणशिक्षाक्षेत्रस्य विकासस्य एव प्रधानं लक्ष्यं भवति एव। परवर्ती प्रश्नः अस्ति, अभिभावकः स्वबालकार्थं शिक्षकेभ्यः किम् अभिलिषते। एकः अभिभावकः स्वस्य बालकाय शिक्षकेभ्यः किम् अभिलाषं करोति एव। स्वपक्षव्यवहारम्, अतिप्रेमप्रदर्शनम्, आत्म अभिव्यक्त्यम्, अवसरकल्पनं, वेशधारणक्षमतां। पश्यामः चेत् समीचीनं विकल्पः अत्र भवति। एक शिक्षकक्षेत्रे अथवा एक अभिभावकरूपेण सर्वदा शिक्षकाणां कृते वक्तव्यम् अस्माकम्, आत्म अभिव्यक्तिप्रकाशार्थम् अवसरप्रकल्पनं करणीयमेव। सर्वदा यदि छात्रः यदि स्वस्य शङ्कां पृच्छति, स्वस्य शङ्कां यदि शिक्षकं पृच्छति, तस्य समाधानम् अपि यदि पृच्छति, तेन सः अग्रिमकाले एक उत्तमछात्रः भवितुम् अर्हति एव। अन्यथा किं भवति, सः यदि सर्वदा तथैव केवलं मौनेन भवति अथवा शिक्षकद्वारा यदि अधिकः आदरितः भवति, तेन तस्य शङ्कानिवारणं न भवति, अग्रे समस्या भवति। अतः सर्वदा किं भवेत्, अभिभावकस्य अपि वक्तव्यम्, आत्म अभिव्यक्त्यर्थं सर्वदा शिक्षकाणाम् अवसरस्य एव प्रकल्पनीयमेव। अतः समीचीनविकल्पः तृतीयविकल्पः एव। परवर्ती प्रश्नं प्रति गच्छामः। संस्कृतशिक्षायोगस्य समयः कः। संस्कृतशिक्षायोगविषये जानन्ति एव, एतस्मिन् विषये स्वतन्त्रं वीडियो अहम् अग्रे निर्मायिष्यामि एव। संस्कृतशिक्षायोगस्य कः समयः अस्ति एव। पश्यामः चेत् समीचीनविकल्पः भवति 1956-57 एव। तस्मिन् समये एव संस्कृत आयोगस्य निर्माणं भवति। प्रथमं संस्कृत आयोगं भवति, यस्य निर्माणं भवति, तत्र मुख्य आसीत् डॉक्टर सुनीता चटर्जी महोदय, अध्यक्ष आसीत् संस्कृत आयोगस्य। कस्य अनुनयेन भवति, कस्य निवेदनेन भवति इत्युक्ते माध्यमिकशिक्षा आयोग यद्भवति 1954-55 तमे वर्षे आगच्छति, मुद्दालियोर् आयोग अथवा माध्यमिकशिक्षा आयोग, तस्य अनुनयेन एव 1956-57 तमे वर्षे एव संस्कृतशिक्षा आयोगस्य आगच्छति एव। द्वितीय संस्कृतशिक्षा आयोग कदा आगच्छति, भवन्तः तत्र कमेण्ट् बाक्स् मध्ये उत्तरं वदन्तु एव।
परवर्ती प्रश्न अस्ति भारतीय शिक्षा आयोगस्य अध्यक्षः कः आसीत्? अत्यन्त सरलः प्रश्नः अस्ति। भारतीय शिक्षा आयोगस्य अध्यक्षः कः अस्ति? पश्यामः चेत् समीचीनम् उत्तरमस्ति डॉक्टर दोला सिंह कोठारी महोदय। कोठारी महोदय भारतीय शिक्षा आयोगस्य अध्यक्षः आसीत्। यत् आसीत् खलु 1964-65 तमवर्षे एव 1964 क्षम्यताम्, अत्र उल्लेखने काचित् समस्या दृश्यते। समीचीनविकल्पः भवति एव 19 क्षम्यताम् डॉक्टर दोला सिंह कोठारी महोदय। समयः आसीत् 1964-65 तमवर्षे एव एतस्य आगमनम् अभवत्। यत् खलु कोठारी आयोग इति अपि उच्यते एव। यथा लक्ष्मणस्वामी मुदालियर् आयोग, तदेव मुदालियर् आयोग इति प्रसिद्धः अस्ति। पुनश्च राधाकृष्ण आयोगो भवति अस्माकं विश्वविद्यालय अनुदान आयोगः इति, विश्वविद्यालय आयोगः इति। जाकिर हुसैन महोदयस्य एव शिक्षाक्षेत्रे तथा किम् अस्ति योगदानं भवति। परवर्ती प्रश्नः अस्ति भारते बालानां विकासे महती समस्या अस्ति। भारते छात्राणाम् अथवा बालानां विकासे का एका समस्या अस्ति? खाद्यपदार्थानां न्यूनता, शिक्षकाणाम् अनवधानता, कुपोषणं, स्थूलता। पश्यामः चेत् समीचीनं विकल्पः अत्र भवति शिक्षकाणाम् अनवधानता। शिक्षकाः ध्यानेन छात्रं न पश्यन्ति, येन छात्राणां विकासः न भवति एव। परवर्ती प्रश्नः अस्ति यदि सर्वेषां बालानाम् एका एव समस्या स्यात् तर्हि तस्याः समस्यायाः समाधानं कथं करणीयम्? यदि कक्षायां यदि सर्वेषां बालानां यदि समान समस्या अस्ति तस्य समाधानं कथं भवेत्? एकैष व्यक्तिशः किमर्थं करिष्यन्ति? एकं छात्रम् आहूय किमर्थं तस्य बोधनं कारयिष्यन्ति? पुनश्च वयानि कनिष्ठानां प्रारम्भिकसमये लघुबालान् पृच्छति, एतदपि सम्यक् न भवति। सामूहिकरूपेण यदा सर्वेषां समस्या समानरूपेण भवति तर्हि अस्माकं बोधनमपि सामूहिकरूपेण भवेत् एव। अतः सम्यक् विकल्पः अत्र सामूहिकरूपेण इति। परवर्ती प्रश्नं प्रति गच्छामः। सत्यं वद धर्मं चर स्वाध्यायान्न प्रमत्तः इत्यादीनि वाक्यानि कीदृशानि मूल्यम् उत्पादयन्ति? जीवनमूल्यानि, राजसिकमूल्यानि, केवलं भारतीयमूल्यानि अथवा तामसिकमूल्यानि? समीचीनम् उत्तरम् अत्र किं भवति भवन्तः विवक्तुम् अर्हन्ति एव। सत्यं वद धर्मं चर स्वाध्यायान्न प्रमत्तः इत्यादीनि वाक्यानि किं वदन्ति एव? पश्यामः चेत् अत्र समीचीनं विकल्पः भवति एव जीवनमूल्यानि। अत्र जीवनस्य महत्त्वपूर्णम् एव दर्शयति। जीवने किं करणीयम् अस्माकं, कथम् आचरणीयम् इत्यादि विषये एव तद्वदति एव। सर्वदा सत्यं वक्तव्यं, धर्म आचरणं करणीयमेव, स्वाध्यायम् एव न परित्यक्तव्यम् इत्यादि विषये कः वदति? इत्यादि वाक्यं जीवनस्य मूल्यं बोधयति। परवर्ती प्रश्नः अस्ति अधिगमः नाम किम्? यदि भवन्तः अग्रे यदा शिक्षाशास्त्रीं करिष्यन्ति तदा एतत् शब्दं सर्वदा पठिष्यन्ति एव। अधिगमः नाम किम्? पश्यामः चेत् अधिगमः नाम भवति शिक्षणम् एव। अधिगमः नाम शिक्षणमस्ति एव। छात्राणां बोधनमेव अधिगमनं भवति। यदा विषयस्य बोधनं सम्पूर्णरूपेण अभवत् तदा अधिगमः अभवत् इति अवगच्छन्तु एव। इत्युक्ते निरन्तररूपेण परिवर्तनं न भूत्वा एकं कार्यं प्रचलति चेत् तद् अधिगमः अभवत् इति वक्तुं शक्नुमः एव। परवर्ती प्रश्नः अस्ति बालभ्यः रोचते, बालानां कृते किं रोचते? कक्षाप्रणाली, कथाप्रणाली, प्रवचनप्रणाली, उपदेशप्रणाली। भवन्तः वक्तुम् अर्हन्ति एव एतेषु का प्रणाली एव समीचीना अस्ति। पश्यामः चेत् सर्वेषां कृते बालानां कृते सर्वेषां कृते कथाप्रणाली एव रोचते। अतः समीचीनविकल्पः भवति अत्र कथाप्रणाली इति। कथाप्रणालीद्वारा एव बालानां कृते सर्वदा शिक्षादानं करणीयमेव। परवर्ती प्रश्नः अस्ति बालबोधार्थं विशेषणं पाठनीयं। पञ्चरात्रं, पञ्चतन्त्रं, चर्पटपञ्जरिका, गीतगोविन्दं। पश्यामः चेत् समीचीनविकल्पः भवति अत्र पञ्चतन्त्रमेव। बालानां कृते पञ्चतन्त्रमेव पाठनीयं। यथा इदानीन्तनबालाः कार्टून् द्रष्टुम् अर्हन्ति तथा बालानां कृते किं पाठनीयं? पञ्चतन्त्रं पाठनीयं। तथा पञ्चरात्रं कस्य रचना अस्ति भवन्तः कमेण्ट् बाक्स् मध्ये वदन्तु। पुनश्च गीतगोविन्दं कस्य कृतिः भवति? एतत् प्रश्नद्वयस्य उत्तरं भवन्तः कमेण्ट् बाक्स् मध्ये वदन्तु। पञ्चरात्रं पुनश्च गीतगोविन्दम्, एतयोः रचनाकारः कः अस्ति? परवर्ती प्रश्नः अस्ति एनसीटी इति विस्तृतं रूपं किम्? एनसीटी इत्यस्य विस्तृतं रूपं किं भवति? राष्ट्रीय माध्यमिक शिक्षा परिषद, एतस्य पूर्णनाम भवति एनसीईआरटी इति। राष्ट्रीय शैक्षिक अनुसंधान परिषद अथवा राष्ट्रीय शिक्षक परिषद अथवा राष्ट्रीय शिक्षण परिषद। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव। एतस्य आङ्ग्लरूपं वदामि नेशनल काउन्सिल ऑफ टीचर्स एजुकेशन। नेशनल काउन्सिल ऑफ टीचर्स, अत्र सम्यक् विकल्पः भवति राष्ट्रीय शैक्षिक अनुसंधान परिषद इति। परवर्ती प्रश्नः अस्ति क्षम्यताम्, परवर्ती प्रश्नः भवति राष्ट्रीय शिक्षा दिवस कस्य महापुरुषस्य जन्मदिनाङ्कः भवति? यद् राष्ट्रीय शिक्षा दिवस वयं परिपालयामः भारते तद् कस्य जन्मदिनम् अनुगुणमेव पालयामः?
मौलाना अब्दुल कलाम आजाद महोदयस्य, सर्वपल्ली राधाकृष्णन् महोदयस्य, जाकिर हुसेन् महाभागस्य, दयानन्द सरस्वती महाभागस्य। पश्यामः चेत् अत्र समीचीनविकल्पः भवति मौलाना अबुल कलाम आजाद महोदयस्य नाम जन्मदिनमेव वयं किं कुर्मः, जन्मदिनाङ्कमेव राष्ट्रियशिक्षादिवसरूपेण पालयामः। तथा सर्वपल्ली राधाकृष्णमहोदयस्य जन्मदिनं वयं गुरुदिवसरूपेण पालयामः। दयानन्द सरस्वती महोदय आसीत् आर्यसमाजस्य प्रतिष्ठाता एव। अतः समीचीनविकल्पः अत्र भवति। भवन्तः ज्ञातवन्तः मौलाना अबुल कलाम आजाद महोदयस्य एवं यत् जन्मदिनम् अस्ति तदेव राष्ट्रियशिक्षादिवसरूपेण एव भारते परिपाल्यते एव। परवर्ती प्रश्नः अस्ति एव ऑपरेशन ब्लैकबोर्ड इत्ययं कार्यक्रमः आसीत्। ऑपरेशन ब्लैकबोर्ड एतत् कार्यक्रमं किमर्थम् आसीत्? प्राथमिकविद्यालयानां कृते, विश्वविद्यालयानां कृते, माध्यमिकविद्यालयानां कृते, नवोदयविद्यालयानां कृते। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवत्येव। ऑपरेशन ब्लैकबोर्ड आसीत् एव विद्यालयं, प्राथमिकविद्यालयानां कृते एव आसीत् ऑपरेशन ब्लैकबोर्ड इति। मित्राणि, एतदेव अद्यतनसत्रम् आसीत् यत्र वयं खलु 30 प्रश्नानां विषये चर्चां कृतवन्तः। अत्यन्तमहत्त्वपूर्णप्रश्नाः आसन्। अग्रिमसत्रे पुनः मिलामः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि, नमस्कारः।